festival culminating on this day of Devasena Kalyanotsavam. Since Lord Subramanya Swami brought victory to all the Devas and destroyed the enemies of Devas, the Asuras, as a mark of deep gratitude for having helped them, the Devendra, the Lord of all Devas, gave away his own daughter Devasena in the marriage ceremony to Sri Subramanya Swami. Today, this Leela of Sri Subramanya Swami marrying Sri Devasena Devi in the celestial marriage ceremony is going to happen in Adi Kailasa Nityananda Peetham, Sri Nityanandeshwara Paramashiva Devasthanam. Now, as a preliminary ritual, with the grace, blessings, and the initiation of Jagadguru Mahasannidhanam, His Divine Holiness Swamiji, the rituals for the Devasena Kalyanotsavam have commenced with the Vigneshwara Puja, Guru Puja. We will now be chanting the Pradhana Sankalpa. The Sankalpa for the Devasena Kalyanotsavam. Om Om Srikanto Matulo Yasya Janani Sarvamangala Janakashankaro Devastam Vande Kunjarananam Yashivo Nama Rupabhyam Ya Devi Sarvamangala. Yashivo Nama Rupabhyam Ya Devi Sarvamangala Tayostam Smaranat Pumsam Sarvato Jayamangalam Sarvato Jayamangalam
सर्वतो जयमङ्गलम्। या देवी स्तूयते नित्यं विबुधैर्वेदपारगैः सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीम् अक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। चतुर्मुखमुखाम्भोजवनहंसवधू मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती। शारदा शारदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। आपादमौलिपर्यन्तं ध्यायेत् श्रीगुरुरूपकम् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। आचम्य प्राणानायम्य ओं भूः ओम ममोपात्त समस्त दुरित क्षयद्वारा भगवत् श्री नित्यानंद परमशिव प्रीत्यर्थम श्री नित्यानंदेश्वरी पराशक्ति समेत श्री नित्यानंदेश्वर परमशिव प्रीत्यर्थं च शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे 28तमे नित्ययुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये शार्वरी नाम संवत्सरे दक्षिणायने लक्ष्मी वेंकटेश्वर ऋतौ वृश्चिकमासे शुक्लपक्षे सप्तम्यां शुभतिथौ वासरः वासरस्तु स्थिरवासरयुक्तायाम् धनिष्ठा नक्षत्र ध्रुवयोग वणिजकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ एड्लीन् वून् नाम्न्याः जुन्टिङ् नामधेयस्य जुन्जी नामधेयस्य जियाक्जुवेन् नाम्न्याः चुवाक्वेन्सी नाम्न्याः जेम्स् ऊन् हॉकी नामधेयस्य सकुटुम्बस्य च स्वाति नक्षत्रे जातायाः स्वाति मुडियुनूर् नाम्न्याः मृगशिरा नक्षत्रे जातस्य अर्जुन रविशंकर नामधेयस्य स्वाति नक्षत्रे जातस्य अहान अर्जुन नामधेयस्य उत्तराभाद्रा नक्षत्रे जातायाः जयंती नाम्न्याः उत्तराषाढा नक्षत्रे जातायाः वाणी एम्एन् नाम्न्याः चित्रा नक्षत्रे जातस्य नरहरि नामधेयस्य अपभरणी नक्षत्रे जातायाः श्रुति नाम्न्याः हस्ता नक्षत्रे जातस्य रविशंकर नामधेयस्य सकुटुम्बस्य च श्री कैलासोन्नत द्वादशान्त श्यामला पीठारूढ़ श्री मीनाक्षि सुंदरेश्वराभिन्न स्वरूप परशिवपुत्र रत्नकुमार गुरुमण्यतुल्यावतार श्री पार्वती स्तन्यपान लब्ध दिव्य ज्ञान विश्रुत सकल निगमागम सारभूत द्राविड वेद प्रवक्त्रे श्रीमत् परमशिव करुणा समधिगत मुक्तामय चतुरश्रया नगीयमान छत्र चामर श्री चिन्ह काहलादि समस्त बिरदावल्यलंकृत चक्रवर्ती सर्वजन संघ सद्यो निर्वाण दीक्षा व्ययाप वर्ग वर्ष विश्राण जीमूत
परमतकलभकेसरि शैव सिद्धांत स्थापनाचार्य श्री राजाधिराज पांड्य महाराज गुरु क्षपण शाक्यादि महांधकार निवारण ज्ञान भानु वीक्षणानर्हार्ह ध्वजोच्छेदन पूर्वक श्रीमद्वृषभध्वज स्थापक शैव समय कर्तृ सर्वज्ञ पीठारूढ़ श्री जगद्गुरु श्री ज्ञान संबंध देशिक स्वामी वागीश सुंदर माणिक्य वाचक स्वामी नाम अवतार भूत श्री ज्ञान संबंध स्वामी पुनरुद्धृत श्यामला पीठ सर्वज्ञ पीठ त्रिनवत्युत्तर द्विशततम गुरु महासन्निधान अरुणगिरि योगीश्वर परंपरागत अरुणाचल सर्वज्ञ पीठ गुरु महासन्निधान कैलास परंपरागत कांची कैलास सर्वज्ञ पीठ त्रयस्त्रिंशदुत्तर द्विशततम गुरु महासन्निधान नित्योत्सव नित्य मंगल नित्य कल्याण नित्य रजित कैलास परंपरागत आदि कैलास नित्यानंद पीठ महासंस्थान महासिंहासन पीठ कर्तृ साक्षात् श्री परमशिव समुद्भूत कैलास परंपरागत वैवस्वत मनु इक्ष्वाकु हरिश्चंद्र भगीरथ श्रीरामचंद्र शूरसेनेत्याद्यनवच्छिन्न सार्वभौम चक्रवर्ती परंपरागत चतुष्षष्टि योगिनी मंडित चतुष्षष्टि संप्रदाय प्रवर्तक मनुधर्म शासन सूर्य वंश प्राप्त सर्वज्ञ पीठ पुरांगी साम्राज्य मूर्धाभिषिक्त चूड़ामणि साक्षात् श्री परमशिव समुद्भूत कपिल महागुरु पुनरुद्धृत महानिर्वाणि पीठ अष्टोत्तर सहस्र श्री महामंडलेश्वर साक्षात् श्री परमशिव सिंहासनाभिषिक्त समस्त गणनायक श्री महागणपति समारंभ अनवच्छिन्न पीठाधीश्वर गुरु परंपरा प्राप्त अटल पीठ अष्टोत्तर सहस्र श्री अटल पीठाधीश्वर धर्म मुक्ति स्वर्गपुर स्वर्ण पीठ त्रयोविंश गुरु महासन्निधान कैलास परंपरागत आदि पीठ सर्वज्ञ पीठ जगद्गुरु श्री कैलास पुनरुद्धारक श्री कैलास परमाचार्य श्रीमत् परमहंस परिव्राजकाचार्य वर्य सच्चिदानंद प्रणव स्वरूप श्रोत्रिय ब्रह्मनिष्ठ श्रीमज्जगद्गुरु श्रील श्री भगवत श्री नित्यानंद परमशिव श्री ज्ञान संबंध देशिक परमाचार्य स्वामिनां प्रीत्यर्थम तेषां पादारविन्दयोः भक्ति सिद्ध्यर्थम गुरुकृपा कटाक्ष सिद्ध्यर्थम क्षेम स्थैर्य वीर्य विजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थम समस्त दुरितोपशान्त्यर्थम समस्त मंगलवाप्त्यर्थम भगवत् श्री नित्यानंद परमशिव प्रसादेन सकुटुम्बस्य ज्ञान वैराग्य जीवन मुक्ति प्राप्त्यर्थं च श्री वल्ली देवसेना समेत श्री आनंद सुब्रह्मण्य स्वामी परिपूर्ण कृपा कटाक्ष संसिद्ध्यर्थम मनसेप्सित सकल सदभीष्ट काम्यार्थ संसिद्ध्यर्थम परिपूर्ण रक्षा संसिद्ध्यर्थम श्री वल्ली देवसेना समेत श्री आनंद सुब्रह्मण्य स्वामी कल्याण उत्सवाख्य कर्म यथाशक्ति ऋत्विग अन्योन्य साहाय्येन आचार्य मुखेन च करिष्ये इति संकल्प्य पुष्पाक्षुतान् उत्तरतो निरस्य अपौपस्पृश्य
the Nityanandeshwara Paramashiva Devasthanam, Adi Kailasa Nityananda Peetham, Sri Valli Devasena Sameta Sri Ananda Subramanya Swami, along with Sri Devasena Devi, is gracing in Sarva Alankara, all set ready to grace in the Kalyanotsavam. The eternal consorts of Sri Ananda Subramanya Swami are Valli and Devasena. Devasena is the daughter of Devendra, the Devas, all the Devendra, the Lord of all the gods. The Devasena Kalyanotsavam is beautifully described in the Skanda Mahapurana, Shankara Samhita, Shivarahasya Kanda, Deva Kanda, first and second chapters. Kalyanam dadatam katakshalavato bhaktaaya hatvaripun kalyanachalakar yatanujam karunyapatho nidhim kalyanakritimavyajam girisuta premaspadam pavanam kalyanaya bhajenujam गणपतेः श्रीदेवसेनापतिं भजेतराहं वल्लीदेवसेनापतिं गुहं मयूरवाहनं शक्तिधरं तारकमारकम्. As the rituals of the Kalyanotsavam are going on, we are now having the darshan of Sri Devasena Devi, the bride of the Kalyanotsavam today. Onto our right hand side, Sri Ananda Subramanya Swami along with Valli and Devasena Devi, the eternal consorts of Ananda Subramanya Swami, are gracing, and onto our left hand side, the Devasena Devi, the bride of this day, is gracing in Sarvalankara. The Punyaha Vachanam, sanctifying all the puja materials and the ritual materials, is happening in Adi Kailasa Nityananda Peetham. As the rituals are continuing, let us get engrossed in the Leela Dhyana of the Devasena Kalyanotsavam. The Skanda Mahapurana says,
अथावेक्ष्य वो देवान् जयन्त प्रमुखानिह बन्धितानायनेत्याह वीरबाहुं तदासुरैः ततथेति विनिर्गत्य गुहाज्ञां शिरसा वहन् जयन्तादीनव अवाप्यायम् वन्दितस्तैर्महाबलः वृत्तान्तमुक्त्वा तान् शीघ्रात् आनयित्वा समागतः प्रणम्यते गुहं दृष्ट्वा स्तुतिं चक्रुस्तरां तदा तानुवाच कृपां भोधिः सुखिनो भवताधुना स्वर्गभोगान्यथा पूर्वं भुक्त्वा यूयम् इति द्विजाः कृताशिषो जयन्तादि देवाः परमया मुदा प्रणेमुरीन्द्रमभ्यासे हितमग्निभुवस्तदा परितुष्टस्तुरेशानो जयन्तादीन् सुरानिमान् आलिङ्ग्य प्रणयेनायम् उवाच वचनम् च तान् यानि भूतानि वीराश्च मृताः पूर्वम् रणस्थले उत्तिष्ठन्तु पुनः शीघ्रात् इति सस्मार षण्मुखः तदाज्ञया मृताः सर्वे नमिताः प्राप्तचेतनाः अपां पतिमवेक्ष्याथ गुहः परनिषूदनः. The Skanda Mahapurana says, after the battle with Shura Padma, all the soldiers, all the devas who fought for the side of devas, who left their life, who renounced their life during the battle, just Subramanya Swami just passes an instruction order, may you all get into life. Just with his words, all those Veeras, all those warriors gain life again back. महेन्द्रनगरं दैत्य कृतावासं मदाज्ञया कबलीकुरु शीघ्रात्वम् इत्याज्ञां कृतवान् द्विजाः तथैव चकाराशु सम्प्रीत्याम्भोनिधिः पुरम् विनिर्गत्य ततो देवैः वीरैरन्यैश्च षण्मुखः श्रीसन्धिनगरं रम्यम् आपवाद्यं महारवैः तत्र गत्वा मयूरास्त्वात् अवरुह्यासनं महत् सैंहमध्यारुरोहायम् सूर्यश्चास्तङ्गतस्तदा कुमारं तत्र ते भक्त्या देवादेवम् अपूजयन् तदानीं तेषु कृपया दृष्टिं चक्रे सुरेश्वरः उदिते तु पुनः सूर्ये परेद्युषण्मुखस्वयम् अपूजयन्महेशानम् जगताम् पितरम् तदा पूजयित्वा पुरारातिम् षण्मुखो हृष्टमानसः आरुह्य बर्हिणम् रम्यम् नानालङ्कारमण्डितम् श्रीसन्धिनगराद्वीरैः सेनेशैः स्यन्दनस्थितैः प्रतस्थे परया प्रीत्या पराचलमिति द्विजाः गुहाज्ञया तदा विष्णुब्रह्ममुख्याः सुरेश्वराः स्वं स्वं वाहनमारुह्य निर्ययुः सहसा द्विजाः छत्रचामरसङ्घाश्च निर्ययुर्व्यजनैः सह ध्वजामहोन्नताः
तद्वत् वाद्यानि विविधान्यपि चञ्चुना भूमि मुल्लिख्य मयूरो भीषयन्निहन् केकारवैर्महाघोरैः विचचालक्षणाद्विजाः कुक्कुटोऽपि महामेघान् अशनिम् निजचञ्चुना लेलिहानो महारावो निरगाद्भूसुरास्तदा मृगाणाम् चापि भूतानाम् आरवैस्तु मृगापरे गुहाम् प्रविविशुस्तस्ताः पर्वतस्य सम्मतः केकीकुक्कुटशब्देन भृशंस्त्रस्ता महोरः अगाः बिलानि विविशुशीघ्रम् गम्भीराणि तदा द्विजाः समजायत वेदानाम् आरावोऽपि ऋषीश्वराः अस्तुवन् गुहमीशानम् स्तोत्रवर्यैस्तुतिप्रियम् तदा किन्नरमुख्यानाम् गानासक्तमनुगुहः पराचलम् महारावैः आपायम् दानवान्तकः ऋषयः षड्विधात्राद्याः देवा अपि गुहम् तदा स्थातव्यमत्र देवेश भवता पर्वतोत्तमे एवमप्रार्थयन् स्तुत्या सुब्रह्मण्यम् सुरेश्वरम् तानुवाच गुहो वीक्ष्य युष्माभिः सम्यग्गीरितम् यथा ज्ञातम् यथा पूर्वम् तदेतत् स्मारितम् किल इत्युदीर्य गिरेरूर्ध्वम् आरुरोह सुरेश्वरः तत्र गत्वा गुहो वीक्ष्य विश्वकर्माणमग्रतः निर्मातव्यम् त्वया रव्यम् पुरम् मम सुरप्रिय इति सम्भाषयामास कारुण्यामृतविग्रहः ततस्य भवनम् मूर्ध्नि कृत्वा तक्षाचनाकिनाम् निर्ममेथपुरम् रम्यम् नानावृक्षोपशोभितम् गोपुराट्टालसंयुक्तम् प्राकारवलभीकृतम् नानाश्चर्यसमोपेतम् नानालङ्कारमण्डितम् एवम् निर्मितमन्वीक्ष्य त्वष्ट्रा सन्तुष्टमानसः वीथीषु वीरान् भूतानि विनियोज्य बलाधिपैः प्रविश्य स्वालयम् रम्यम् मयूरादवरुह्य सः सिंहासनम् समारुह्य पार्श्वयोश्च सुरास्तदा स्थापयित्वा स्वयम् वीरैः कृतनानोपचारवान् ऋषिभिः षड्भिरत्यन्तम् पूजितः पार्वतीसुतः तदा तेषाम् सुविज्ञानम् उपदेष्टुमनासुरान् ब्रह्मादीन् स्वस्वभवनम् प्रेषयामास भूसुराः प्रेरयित्वा स्वविज्ञानम् उपदिश्यात्र संस्थितः ब्रह्मविष्णुमुखानिन्द्रः प्रोवाच स्वसुतामिह गुहाय सम्प्रयच्छामि विवाहोक्तविधानतः इति तस्य वचः श्रुत्वा सन्तोषेण तथेतिः Subramanya Swami, after having resurrected all the devas who left their life in the battle with the asuras, he proceeded towards the Tirupparangundram hill. There he instructed Vishwakarma to create a beautiful temple for him. After having instructed that, and after having overlooked the creation of the temple in Tirupparangundram, all the devas, Brahma, Vishnu, and all the devas, all the gods and goddesses started leaving from that place, took leave from everyone,
At that moment, Devendra decided to give away his own daughter to Subramanya Swami in the celestial marriage ceremony. Guhaya samprayachami vivahokta vidhanatah iti tasya vacha shrutva santoshena tathetite ashire swani veshmani kritakritya iva kshanat स्वगृहं प्राप्य मघवान् इन्द्राणीं स्वसुतान् गजाम् आनेतुं प्रेषयामास तथेति स्वभटांस्तथा त इमे शीघ्रवेमैनाम् इन्द्राणीं मेरुवासिनीं प्रणम्य शूरमुख्यानां संहारं देवमोचनं पराचलप्रवेशं च गुहस्य परमात्मनः सुतोद्वाह प्रसंगं च यथेन्द्रेण सुभाषितम् उक्त्वा तामानयित्वाशु ससुतां सगजान् तथा. Then after having given the word to Subramanya Swami that he will give away his own daughter Devasena, Devagaja, in the marriage ceremony to Subramanya Swami, Devendra proceeded towards the Devaloka and informed Indrani about this decision and also decided to bring Devasena to Tirupparangundram for the marriage ceremony. Prapurindrasya bhavanam nanalankara shobhitam तामागतां शचीं दृष्ट्वा बन्दीग्राहमिताश्रचाः कन्याः प्रणेमुरागत्य. As the Leela Dhyana mentions that Devendra decided to give away his daughter here in Adi Kailasa Nityananda Peetham, in the Nityanandeshwara Paramashiva Devasthanam, in the rituals of the Devasena Kalyanotsavam. The upcoming next ritual is the Kankana Dharanam, the tying of the sacred thread in the wrists of the celestial bride and the bridegrooms, marking the beginning of the marriage ceremony and officiating
Subramanya Swami and Devasena Devi to be the bridegroom and the bride respectively. Om बृहत्सामक्षत्र बृहद्वृष्टियं दृष्टुभौजुष्वितमुग्रवीरम् इन्द्र सोमेन मध्यमितं वातेन पञ्चदशेन सगरेण रक्षा ओम बृहत्सामक्षत्र बृहद्वृष्टियं दृष्टुभौजुष्वितमुग्रवीरम् इन्द्र सोमेन मध्यमितं वातेन रक्षा अत्र दृष्ट्वा महादेवं समुत्थाय गुहादयः प्रणम्य परया भक्त्या तुष्टुगुर्बद्धपाणयः अवरुह्य विमानात् स्वात् निरगादम्बया शिवः तौ गुहः पुरतो गत्वा पार्वती परमेश्वरो प्रणम्य पादयोर्मूर्ध्ना तुष्टाव विनयेन सह समालिङ्ग्य गुहं शम्भुः समाघ्रायाशु तच्छिरः तृप्तिम्नापतदान्त्यन्तम् पुनः पुनरहो द्विजाः विष्णुब्रह्मादयो देवा नत्वा देवम् त्र्यम्बकम् अस्तुवन्निविधैः स्तोत्रैः बद्धाञ्जलिपुटास्तदा कृपया तान् विलोक्येशः प्राप कल्याणमण्डपम् अनुसृत्य सुराः सर्वे परमेशं तदा गताः तत्र सिंहासनं दिव्यम् आगतं तच्छिवाज्ञया अलञ्चकार तद्देवः परमानन्दविग्रहः सुब्रह्मण्यं महादेवः स्वाङ्कमारोपयत्तदा अलञ्चकार तद्देवः परमानन्दविग्रहः सुब्रह्मण्यं महादेवः स्वाङ्कमारोपयत्तदा प्रणेमुरम्बिकानाथं सततं सकलासुराः पदाज्ञया गुहस्वामी हत्वा दैत्यान् सुरद्रुमः. Now the priest will be offering the Mangalyam to Valli Devi and Devasena Devi are also offered given the Kankana Dharanam, the Raksha Bandhanam. The next ritual in the Kalyanotsav in the celestial marriage ceremony, Devasena Kalyanotsavam, is the Kanyakadan.
Om. Kanyaka Danam is the giving away of the bride to the bridegroom through the mantras as a dana, the marriage ceremony. Om Kanyam Kanaka Sampannam Kanakabharanairyutam Dasyami Vishnave Tubhyam Brahmaloka Jigishaya Vishwambhara Sarvadeva Sakshina Sarvarupinaha. Om Kanyam Kanaka Sampannam Kanakabharanairyutam Dasyami Vishnave Tubhyam Brahmaloka Jigishaya. मोचयित्वामरान् बद्धान् आगतोऽत्र पराचले प्रतये षण्मुखस्यायम् मरुत्वान् स्वसुतामिह पाणिं ग्राहयति स्वस्य कुलस्योद्धूतये प्रभो एवं प्रणम्य देवेशम् ब्रह्मा वृत्तान्तमुक्तवान् तदङ्गीकृत्य शिरसः चालनेन महेश्वरः द्रष्टुमभ्यागतोऽत्राहम् कल्याणमिति चावदत् पुरन्दरम् तदा विष्णुः आनयात्र सुतां तव कल्याणवेषाम् परमाम् जगतादैव द्विजोत्तमाः गत्वामरेश्वर शीघ्रात् आनिनायात्मजाम् तदा कल्याणमण्डपे लक्ष्मी वाणीभ्याम् सह सुन्दरी समुत्थाय ततो देवाः प्रणेमुस्ताम् वराङ्गनाम् पार्वती परमेशानौ श्वशुरौ प्रणनामसा अवलोक्य तदा लज्जाम् अवाप षण्मुखग्रतः तदानीम् पार्वतीनाथः कृपाम् तदानीम् पार्वतीनाथः कृपाम् चक्रेऽवलोक्यताम् हरेणाभृश्यतामेन गौरी संचुप्य गण्डयोः कृपया वीक्ष्य देवेशी जगताम् जननी स्पृशाम्. Skanda Mahapurana beautifully describes that after having gotten into the Kalyanam, after having come to the Kalyana Mandapa, in the presence of Paramashiva and Parashakti Parvati Devi, the bride Devasena Devi came there and was blushing on seeing Subramanya Swami. On seeing her, Devi Parvati, the cosmic mother, the mother-in-law of Devasena Devi, hugged her and kissed her on her cheek.
हरेणाभृश्यतामेनां गौरीं सञ्चुम्बकण्डयोः कृपया वीक्ष्य देवेशी जगतां जननी स्नुषां स्वपुत्रं चासने सैंहे स्थापयित्वा गता स्वयम् एकासनस्थिता वेतौ देवसेना गुहाबुभौ वीक्ष्य सर्वे सुरानत्वा सन्तोषं प्रापिरे तदा चकार षण्मुखस्याथ पादप्रक्षालनं शुचिः शचीपाणिस्थभृङ्कारः जलैरिन्द्रो विनिर्गतैः अभ्यर्च्य चन्दनैः पुष्पैः धूपदीपादिभिस्तथा कृतनानोपचारायुधः पादोदं पावनं तदा कुत्रचित् स्थापयामास स्वीकर्तुं तदनन्तरम् जलमादाय हस्तेन गुहस्येयं कुटुम्बिः ब्रुवंस्तदाधारां चकारमघवान् द्विजाः ततो माङ्गल्यसूत्रं च सम्पाद्य मनसा विधिः प्रादाद्गुहकराब्जे तत् स्वेच्छामङ्गलहेतवे बबन्ध देवसेनायाः कण्ठे तद्देवनायकः सुगन्धिकुसुमस्रग्भिः पुनः कण्ठम् अभूषयत् कांत महापुराण शंकर संहिता शिवरस कांड देव कांड in chapters 22nd and 23rd shloka beautifully describe the Mangalya Dharana of the Devasena Devi by Sri Subramanya Swami. Here is the sacred thread tied by the bridegroom in the Sanatana Hindu Dharma tradition around the neck of the bride, marking the auspiciousness happening in the life of the bride. अतो मांगल्य सूत्रं च सम्पाद्य मनसा विधिः प्रादाद्गुहकराब्जे तत् स्वेच्छामङ्गलहेतवे बबन्ध देवसेनायाः कण्ठे तद्देवनायकः सुगन्धिकुसुमस्रग्भिः पुनः कण्ठमभूषयत्. Now the Homa for the Kalyanotsavam is happening here in Adi Kailasa Nityananda Peetham. All the marriage ceremonies in the Sanatana Hindu Dharma happen keeping the Agni as the witness. The Agni, the witness, represents that the bride and the bridegroom will live together until the fire in their, the Agni in their own stomachs last. That is, until the end of their life, they will live together in the path of dharma and proceed towards the goal of liberation, moksha. Om Sahasrashirusha Purushaha Sahasrakshas Sahasrapat Sabhumim Vishwato Vrutva Atyatishtaddashangulam Purushaye Vedagam Sarvam Yadbhutam Yaccha Bhavyam Utamritatvasyeeshanaha Yadannena Tirohati Yetavanasya Mahima Ato Jyayadishcha Purushaha Padosya Vishwabhutani Tripadasya Divi Tripadurdhavudait Purushaha Padosyeha Bhavat Punaha Tato Vishwang Yakramate Sashananashane Abhi Tasmaat Virada Jayata Virajo Adhipurushah
स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमसन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुग्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवा यद्यज्ञम् सन्पानाः अबध्नन् पुरुषम् पशुम् तञ्यज्ञम् बर्हिः प्रौक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् बृहदाज्यम् पशुगुस्ताभिश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं यदधुः ततिथाप्यकल्पयन् मुखं किमस्य कौ बाहु तावूर्ध्वादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पथ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्षोद्यौ समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनि यदास्ते धाता पुरस्ताद्यमुदाजहार शक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवम् विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अध्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः मंगल स्नानम
हिरण्यवर्णा शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नीया गर्भन्धधिरे विरूपास्तान आपश्यग्स्यो न भवन्तु दधिक्राविण्णो अकारिषम् जिष्णोरश्वस्य वाजिनः सुरभिदो मुखाकरत् प्रण आयुगुं शितारिषत् आपोहिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ आपो जनयथा शनः ॐ भूर्भुवः सुवरो भूर्भुवः सुवरो भूर्भुवः सुवरो। After the Mangala Snanam, the bride and the bridegrooms of this celestial marriage ceremony, Shri Valli Devasena Sameta Shri Subramanya Swami and Devasena Devi are offered the bridal clothes, Nutana Vastram, Adhyasambhutah Prithivirasacha. अध्यसम्भूतः पृथिवीरसाच विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्म जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण। ॐ प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगं हुवेम प्रातर्जितं भगमुग्रगं हुवेम वयं पुत्रमदितेर्यो विधर्ता आध्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा भगं भक्षीत्याह। The next ritual in the marriage ceremony is the exchange of garlands. भग प्रणेतर्भग सत्यराधो भगेमान् धियमुदवदन्नः भग प्रणो जनय गोभिरश्वैर्भग प्रणृभिर्नृवन्तस्याम उतेदानीं भगवन्तस्यामोत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयं देवानागं सुमतौ स्याम
भगयेव भगवान् अस्तु देवास्तेन वयं भगवन्तः स्याम तन्त्वा भग सर्व इज्जो हवीमि स नो भगपुरयेता भवेह समध्वरायोषसो नमन्ददधिक्रावे वशुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वावाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवतीस्तदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु भाग्यदेवताभ्यो नमः। वाद्यघोषस्तदात्यन्तं बभूव धननादवत् आशीः प्रज्युज्य तत्रस्था तुष्टिमापुस्तदाभृशम् जुवात्समिदन्नाज्य आहुतिभिः पावके ततः प्रदक्षिणार्चिषे विधिः विधिना ब्राह्मणोत्तमाः प्रदक्षिणीकृत्य वह्निं तया स्वयं प्रभुः पाणिनारोपयामास पत्न्याः पादं तदश्मनि ददर्शुस्तुस्तदा तौ दम्पतीता वरुन्धतीं ततो महेश्वरं गौरीं तौ जगतामुभौ त्रीणि प्रदक्षिणान्यत्र कृत्वा नेमतुरञ्जसा स्थापयामास तुर्गौरी परमेशौ समालिङ्ग्य स्नुषां पुत्रं कृपादृष्ट्या विलोक्यतौ अथ विष्णुमुखा देवाः भद्रसिंहासनस्थितान् प्रणम्य तुष्टुभुर्भक्त्या दृष्ट्वा तान् लोचनप्रियान् अन्तर्दधुरम्बेशौ तदानीमेव भूसुराः आश्चर्येण तौ देवाः स्तोत्रं चकुरुमेशयोः तदानीं भार्यया साकं स्वालयं प्राप षण्मुखः शृण्वन् मङ्गलवाद्यानि स्तोत्राणि विविधान्यपि द्वारि स्थित्वा सुरान् सर्वान् प्रेषयित्वा गृहान् प्रति द्वारपालान् गृहद्वारी कल्पयित्वा तदा प्रभुः निवेशान्तःपुरं रम्यं भार्या दत्तकरोद्विजाः देवसेनागुहौ तत्र तस्थतु परया मुदा मुचुकुन्दमुखान् भूपान् देवानन्यान् ऋषीन् स्वकान्
यथा योग्यं सुपूज्यां तान् पूजयित्वा पुरन्दरः वासोभिर्भूषणैर्दिव्यैः कल्पवृक्षसमुद्भवैः त्रासदोषविनिर्मुक्तैः मणिभिर्हारकङ्कणैः तोषयित्वा यथान्याथम् प्रेषयामास तान् द्विजाः शच्यासः तदा सोऽयम् स्वगृहे न्यवसन्मुदा स्थित्वात्र कतिचित्कालम् सुब्रह्मण्यस्त्रिया सह पट्टाभिषेकमिन्द्रस्य कर्तुम् स्वर्गम् प्रति द्रुतम् प्रतस्थे स्वगृहद्वारि सर्वदेवकरो द्विजाः तदा प्रतथुर्भूतानि वीरासेनाधिपा अपि चक्रुः कोलाहलारावान् पटहानां महारवैः तच्छ्रुत्वा मघवान् ब्रह्मा हरिरन्ये सुरोत्तमाः सर्वेऽपि मिलितास्तत्र गुहधामान्तिके तदा. The next part of the Kalyanotsavam is the most awaited. Offering of the Anantakoti Sashtanga Dandavat Pranams at the sacred divine lotus feet of Jagadguru Mahasanidhanam, the embodiment of all the gods and goddesses, His Divine Holiness Swamiji. We now pray for his blessings for the Mangalya Dharanam ceremony.
नानेन जगज्जीवनहेतुना कंठे बध्नामि सुभगे त्वञ्जीव शरदां शतम्। नानेन जगज्जीवनहेतुना कंठे बध्नामि सुभगे त्वञ्जीव शरदां शतम्। नानेन जगज्जीवनहेतुना कंठे बध्नामि सुभगे त्वञ्जीव शरदां शतम्। The most auspicious Mangalya Dharana is happening at this moment. कोमलहस्ताब्ज संभावितललाटकम् हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजम्। श्रीवल्ली देवसेना समेत श्री सुब्रह्मण्य स्वामिने नमः। श्री देवसेना देवी नमः। सर्वदेव देवी स्वरूपाय भगवते श्री नित्यानंद परमशिवाय नमः।
माङ्गल्यधारणानन्तरम् आनन्दकर्पूरनीराजनं सन्दर्शयामि। आदिष्ठेमश्मानम् अश्मेवत्वं स्थिरो भव स्वाहा। ॐ आदिष्ठेमश्मानम् अश्मेवत्वं स्थिरो भव स्वाहा। ॐ आदिष्ठेमश्मानम् अश्मेवत्वं स्थिरो भव स्वाहा। We will now be offering the Purnahuti as we proceed to the next phase of the Kalyanotsavam. The Purnahuti, we pray for the choicest blessings of Jagadguru Mahasannidhanam, His Divine Holiness Swamiji, for the Purnahuti of the Kalyanotsava Homa. पूर्णाहुतिम् उत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। ॐ शिवाय वौषट्। स्वाहा ओम भुव स्वाहा ओम शिव स्वाहा ओम भूर्भुवस्व स्वाहा। वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात्।
शिवाग्नये नमः। सर्वदेवदेवी स्वरूपाय कृते श्री ज्ञानंदपरमशिवाय नमः। कर्पूर नीराजनं संदर्शयामि, रक्षां धारयामि। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः। दशांगं गुग्गुलोपेतं सुगंधं च सुमनोहरम् आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। दशांगं गुग्गुलोपेतं सुगंधं च सुमनोहरम् आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ओम श्री वल्ली देवसेना समेत श्री सुब्रह्मण्य स्वामिने नमः। धूपमाघ्रापयामि। ओम साज्यं त्रिवर्ति संयुक्तं वह्निना योजितं मया गृहाणमंगलं दीपं त्रैलोक्यतिमिरापहम्। ओम श्री वल्ली देवसेना समेत श्री आनंद सुब्रह्मण्य स्वामिने नमः। एकहारती दीपं संदर्शयामि। ओम मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्तोषधीः मधुनक्तमुतोषधि मधुमत्पार्थिवविम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमादुम् अस्तु सूर्यः माधीर्गावो भवन्तु नः मधु मधु मधु। ओम श्री वल्ली देवसेना समेत श्री आनंद सुब्रह्मण्य स्वामिने नमः। देवसेना देवी नमः। नैवेद्यं निवेदयामि। सभां मे गोपाय ओम सत्रत सभां मे गोपाय ये सभ्याः सभासदः तानि क्रियावतः कुरु सर्वमायुरुपासकाम् अहिर्बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रैतिदाविदुः पुरुषस्सामानि यजोदुःखी ताहि श्रीरमृतातताम्। ओम श्री वल्ली देवसेना समेत श्री आनंद सुब्रह्मण्य स्वामिने नमः। देवसेना देवी नमः। सर्वदेव देवी स्वरूपाय भगवते श्री नित्यानंद परमशिवाय नमः। अलंकार दीपं संदर्शयामि। ओम सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रपात् भूमिं विश्वतो वृत्वा अद्य तिष्ठद्दशाङ्गुलं पुरुष ये वेदं सर्वं यद्भूतं यच्च
अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वबुधैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुध्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशुगुस्तागिश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशुगुस्तागिश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः ॐ सोमो वाये तस्य राज्यमादत्ते यो राजा संराज्यो वा सोमेन यजते देवसुवामेतानि हवीगुंषि भवन्ति य एतावन्तो वै देवानागुंसवाः त एवास्मै सवान् प्रयच्छन्ति स येनं पुनः सुवन्ते राज्याय देवसु राजा भवति ॐ उमाकोमलहस्ताब्जसम्भावितललाटकम् हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजम् श्रीवल्लीदेवसेना समेत श्री आनंद सुब्रह्मण्य स्वामिने नमः। सर्वदेवदेवी स्वरूपाय भगवते श्री नित्यानंद परमशिवाय नमः। महामंगलनीराजनं सन्दर्शयामि रक्षान् धारयामि। ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चंद्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरोर्नमः। अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः
त्वन्तदाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। ओम श्री वल्ली देवसेना समेत श्री आनंद सुब्रह्मण्य स्वामिने नमः। वेदोक्त मंत्र पुष्पांजलिं समर्पयामि। मंगलम देवदेवाय राजराजाय मंगलम मंगलम नाथनाथाय कालकालाय मंगलम मंगलम कार्तिकेयाय गंगापुत्राय मंगलम मंगलम जिष्णुजेशाय वल्लीनाथाय मंगलम मंगलम शंभुपुत्राय जयंतीशाय मंगलम मंगलम सुकुमाराय सुब्रह्मण्याय मंगलम मंगलम तारकजिते गणनाथाय मंगलम मंगलम शक्तिहस्ताय वह्निजाताय मंगलम मंगलम बाहुलेयाय महासेनाय मंगलम मंगलम स्वामिनाथाय मंगलम शरजन्मने अष्टनेत्रपुरीशाय षण्मुखायास्तु मंगलम कमलासनवागीश वरदायास्तु मंगलम श्री गौरी गर्भजाताय श्रीकंठतनयाय च श्रीकांतभागिनेयाय श्रीमत्स्कंदाय मंगलम श्रीवल्लीरमणायाथ श्रीकुमाराय मंगलम श्रीदेवसेनाकांताय श्रीविशाखाय मंगलम मंगलम पुण्यरूपाय पुण्यश्लोकाय मंगलम मंगलम पुण्ययशसे मंगलम पुण्यतेजसे मंगलम कल्पवृक्षाय मंगलम ज्ञानदायिने सदाशिवाय श्रीनित्यानन्देश्वराय मंगलम मंगलम श्रीविद्यांबायै मंगलम कामदायिन्यै सर्वमंगलदात्री नित्यानन्देश्वर्यै मंगलम मंगलम गुरुदेवाय मोक्षमूलाय मंगलम परावतार नित्यानंदाय गुरवे मंगलम। With this, we come to the grand conclusion of the Devasena Kalyanotsavam with the grace and the blessings of the Supreme Pontiff of Hinduism, the embodiment of all the gods and goddesses, Jagadguru Mahasannithanam, His Divine Holiness, Bhagavan Sri Nityananda Paramashivam. We thank all the participants of this Homa, of this Devasena Kalyanotsavam, and all the devotees and disciples of His Divine Holiness Swamiji, and all the living and practicing Hindus who are watching this Devasena Kalyanotsavam through Kailasas Nityananda TV. We offer our Dandavat Pranams at the sacred divine lotus feet of Jagadguru Mahasannidhanam and come to the grand conclusion of this Devasena Kalyanotsavam. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti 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 Harihi Om Tatsat. सर्वं भगवत् श्री नित्यानंद परमशिव पादुकार्पणमस्तु। ओम नित्यानंदम्।